ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वम् यद्भूतं यश्च भव्यम् उदामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराजजायत विराजो आदिपुरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीद्धाज्यम् ग्रीष्म युष्म शरद्दविः सप्तास्यासन् परुदयः त्रिसप्त समिदकृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साद्यार्षयष्टय तस्माद्यज्ञात् सर्वहुतः सम्पृतं पृजदाज्ञम् पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रजश्चामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयादतः गावोह जज्ञिरे तस्माज्जाता जावयः यत्पुरुषं व्यददुः कदिदा व्यकल्पयन् मुखं किमस्य कौ बाहु काहुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्यां रुद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखानिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमि तत्रोत्रात् तथा लोकाकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विपदन यथास्ते दाता पुरस्ताद्यमुजा जहार चक्रप्रविद्वान् प्रजिदश्रतश्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाहं महिमानश्च तन्ते यत्र पूर्वे साद्या सन्ति देवाः अभ्यः सम्भूत पृथिव्यैरशाश्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधत् रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे
वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चर्विगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋतं ब्राह्मञ्जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे भेष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनुषाणाम् अमुं मनुषाणाम् सर्वं मनुषाणाम् हरिः ओम्।